नमस्कारः भवतां सर्वेषां अस्मिन् पाठ्यक्रमे स्वागतम्। अद्य वयं भारतीय कालगणना इति विषयं पठामः। भारतीय कालगणनायां द्वादश मासाः भवन्ति। द्वादश मासानां नामानि कानि कानि इति वयं अद्य पश्यामः। चैत्रः, वैशाखः, ज्येष्ठः, आषाढः, श्रावणः, भाद्रपदः, आश्विनः, कार्तिकः, मार्गशीर्षः, पौषः, माघः, फाल्गुनः इति द्वादश नामानि भवन्ति। एते मासाः चान्द्रमासाः इति कथ्यन्ते। एते तु द्वादश मासाः सन्ति। मासः इत्युक्ते अर्थात् चान्द्रमासः इत्युक्ते अमावास्यातः द्वितीय अमावास्यापर्यन्तम् एकः चान्द्रः मासः। अमान्ताद् अमान्तं हि चान्द्रो हि मासः इति ज्योतिषशास्त्रं वदति। अत्र द्वादश नामानि दत्तानि सन्ति। चैत्रः, वैशाखः, ज्येष्ठः, आषाढः, श्रावणः, भाद्रपदः, आश्विनः, कार्तिकः, मार्गशीर्षः, पौषः, माघः, फाल्गुनः इति। अधुना द्वादशमासैः एकः संवत्सरः भवति। तत्र एकस्मिन् संवत्सरे षड् ऋतवः भवन्ति। ऋतुः इत्युक्ते सीसन् इति वदामः। तर्हि मासानाम् अनुगुणं तत्र ऋतूनां विभागः कथम् इति अत्र अवलोकयामः। द्वादशमासाः सन्ति, षड् ऋतवः भवन्ति। तत्र चैत्रवैशाखयोः वसन्तऋतुः, ज्येष्ठ आषाढयोः ग्रीष्मऋतुः, श्रावणभाद्रपदयोः वर्षा ऋतुः, आश्विनकार्तिकयोः शरद् ऋतुः, मार्गशीर्षपौषयोः हेमन्तः ऋतुः, माघफाल्गुनयोः शिशिर ऋतुः। एवं षड् ऋतवः भवन्ति। पुनः वदामः, चैत्रवैशाखयोः वसन्तः, ज्येष्ठ आषाढयोः ग्रीष्मः, श्रावणभाद्रपदयोः वर्षार्तुः, आश्विनकार्तिकयोः शरदृतुः, मार्गशीर्षपौषयोः हेमन्तऋतुः, माघफाल्गुनयोः शिशिरऋतुः। एवम् एकस्मिन् संवत्सरे द्वादशमासाः, षड् ऋतवः च भवन्ति। एवं संवत्सरस्य विभागः अस्ति।